अच्छा तस्मादुरारभणीय आरंभ करणीय ना, वो यहाँ पे कुछ मैसेज कर देंगे जी मैम। सर्वेभ्यो नमो नमः। इदानीं कालः किञ्चित् अवशिष्यते। यदि आज्ञा स्यात् तर्हि समारम्भः विधेयः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अरुणकिरणजालै रंजिता सावकाशा पीडितजपबटीका पुस्तिका भीतिहस्ता इतरकरवराढ्या फुल्लकल्हार संस्था निवसतु हृदि बाला नित्यकल्याणशीला। मान्याः अस्य संस्कृतशौर्यम् इत्यभिधेयस्य उपक्रमस्य संचालकाः राजकुमार मिश्रमहाभागाः, विशेषतः तत्र सौभाग्येन अवलम्बितस्य श्रीमतां साक्षात् विद्या बृहस्पतिमपि पारेगतां मिश्रमहोदयानां येषां वाग्वैदुषी कांश्चन वर्जयति, येषां प्रतिभा, येषां पाठनशैली पाषाणानपि अवबोध्यं सक्षमा, स्फीतं वचः स्पष्टं समुद्घोषः सर्वमपि तेषां प्रमाणिकमासीत्। एवं भूतानां मिश्रमहोदयानां संस्मृतौ एषः कार्यक्रमः समायोज्यते। विशेषतः अस्मन्मित्राणि अत्यन्तं कृतभूरिपरिश्रमाः श्रीमन्तः आचार्याः रमाकान्त पाण्डेवर्याः अस्माभिः अनुबुध्यन्ते किञ्च अनुनूयन्ते। येषां सदभिख्येन अयं कार्यक्रमः मिश्रपादानां गुरुवर्याणां संस्मृतौ समारब्धः। अत्र अस्य यन्त्रस्य उपक्रमस्य मम विशिष्टं ज्ञानं नास्ति, तथापि मन्येऽहमत्र तादृशाः विद्वांसः समवेताः येषां समक्षं किमपि अहं समुदीरयामि तदेव प्रमाणिकं भविष्यति। यद्यपि पूज्यपादानां गुरुवर्याणां मिश्रमहोदयानां सर्वत्रापि शास्त्रेषु अभ्यासः आसीत्, तेषां
तेषां स्वभावः उदारचेतसः आसन्। किं करणीयं? यत् तैः पाठितं तत् पठित्वा एव, यदि कदाचित् पाठः तैः न दृष्टः तद्दिने तेषां पाठः न जातः। एतत् कर्म अत्यन्तं प्रामाणिकं भवति। विदुषां यद्यपि येषां ज्ञानं शाश्वतिकमस्ति तथापि एवं भूतानां महापुरुषाणां विज्ञानं शास्त्रविषये कदापि अनवधानपूर्वकं न भवति। तत्रापि सर्वत्रापि सावधानेनैव भवितव्यम् इति सूचयन्तः ते अस्मान् पाठितवन्तः। तेषामेव कृपा यदद् वयं जीवामः, सुखेन जीवामः, सर्वं प्राप्नुमः। अस्मिन् विषये अधिकं नाहं वदामि। पुनश्च अहं वदामि तेषां महान् अभ्यासः लघुशब्देन्दुशेखरे, प्रभास्यन्दुशेखरे, व्युत्पत्तिवादिग्रन्थे, भूषणसारे को न आसीत्, सर्वत्र आसीत्। अहमासं, मान्यः रमाकान्तपाण्डेवर्य आसन्, दिनेशगर्गमहोदय आसन्, अखिलेश्वर शुक्लमहाभागा आसन्, एकः अस्माकं महात्मा आसीत् रामकृपालमहोदयः, अतीव लिप्सुः, अतीव जिज्ञासुः। अन्ये च छात्राः आसन्। सर्वेषामपि उपकारः गुरुभिः कृतः। अस्माकम् अनन्तरम् अन्येपि छात्राः आगताः। तेषामपि उद्बोधनं पाठनं गुरुभिरेव कृतम्। अद्यत्वे बहवः छात्राः मत्सम्पर्के भवन्ति। ते वदन्ति कि साक्षात् तदनन्तरं तैरेव वयं पाठिताः। अत्यन्तं श्रद्धालवः छात्राः भवन्ति। अहं तेषां संस्मृतौ, तेषामेव चरणौ नत्वा, चरणौ संस्मृत्य किमपि वक्तुमेहे। अयं प्रभासेन्दुशेखरः इत्याख्यः ग्रन्थः सुप्रसिद्ध एव। व्यञ्जनावृत्तेः काव्यभूतोऽयं ग्रन्थः। प्रतिपदं प्रतिवाक्यम् अत्र व्यञ्जनात् तिष्ठति। सामर्थ्यं स्यात् भाष्यं वा आधारीकृत्य तर्काश्च उपजीव्य अयं ग्रन्थः समारब्धः आचार्येण। अहम् एतत् बहुधा निवेदयामि। नागेशस्य कश्चित् विलक्षणः प्रभावः। आचार्यः नागेशः यद्वक्ति सर्वं भाष्यमुपजीव्य वदति। प्राचां मतं भाष्याविरोधेन भवितव्यं, परन्तु नागेशस्य मतं नास्ति। नागेशः एवं वदति, यदि भाष्यकर्ता उक्तं तदेव प्रमाणमस्ति, अनुक्तं प्रमाणं न भवति। यथा वेदे यस्य विधानं नास्ति, यस्य निषेधः नास्ति, तस्य समाचरणम् अनाचरणं वा न हिक्कावत् छिक्कावत् न पुण्याय न पापाय, तथैव भाष्ये येषां सिद्धान्तानां साक्षात् कण्ठरवेन परम्परया वा निमिषितेन इंगितेन चेष्टितेन वृत्तेन वा तत् तेषाम् उपजीव्यं नोपलभ्यते। तेषां सिद्धान्तानां प्रामाण्यं नास्ति इति नागेशस्य विशिष्टा काचित् मतिः। भवद्भिर्प्रभासेन्दुशेखरस्य अध्ययनस्य उपक्रमे प्रथमतः पूज्यैः आचार्यैः श्रीरमाकान्तपाण्डेवर्यैः यदागमास्तद्गुणीभूताः तद्ग्रहणेन गृह्यन्ते इत्याख्या परिभाषा यथा पठितव्यं यथा विधानं भवद्भिरधिगता। तदनन्तरम् अत्यन्तं नदीष्णैः छात्रैः इदानीम् अध्यापकत्वम् उपगतैः श्रीमद्भिः
यदुवीर ब्रह्मचारी महोदय प्रथमा परिभाषा या परिभाषा अक्षर समाम्नायम् उपजीव्य तिष्ठते तस्याः परिभाषायाः अध्ययनं कृतम्। इदानीं मन्येऽहं मम यथा भानमस्ति प्रामाणिकं न वदामि तृतीयः दिवसः इति अहं यथा मति यथा शक्ति जाने। तत्र कस्याः परिभाषायाः प्रतिपादनं स्यात्। प्रथमा परिभाषा मंगलाचरणस्य समनन्तरं व्याख्यानतो विशेषप्रतिपत्तिः नैसन्देहादलक्षणं तदनु कार्यकालपक्षस्य व्याख्यानं कार्यकालं संज्ञा परिभाषा यथोद्देशं संज्ञा परिभाषं पश्चात् एकान्ताः अनेकान्ताः नानुबन्धकतम् आसारूप्यं नानुबन्धकतम् अनैजन्तत्वं किंवा अनेकालत्वम् इत्यादि परिभाषानां विवेचनं विधाय पुनश्च व्याख्या उभयगतिरिः भवति। कृत्रिमाकृतमेव कृत्रिमे कार्यसम्पत्त्या इत्यस्य अपवादभूतां परिभाषाम् आह उभयगतिरिः भवति। पश्यन्तु तावत् एताः परिभाषाः सामान्यसन्दर्भे उपयुक्ताः भवन्ति। कस्यापि ग्रन्थस्य अध्ययनं भवति तस्य मूलभूताः ये सामान्यसिद्धान्ताः भवन्ति ते सिद्धान्ताः अस्माभिरवश्यमेव विज्ञेयाः। तत्र अस्य ग्रन्थस्य प्रभासेन्दुशेखराख्यस्य ग्रन्थस्य बहव्यः टीकाः वर्तन्ते। जयदेवमिश्रकृता अत्यन्तं विलक्षणा व्याख्या, अन्याश्च विलक्षणाः व्याख्याः वर्तन्ते। परन्तु भूतितिलकं तथा पाठेयं प्रसूते छात्राणां कृते येन छात्रेण केवलस्य एकस्य ग्रन्थस्य किं वा समग्रस्य अहं वक्तुं न उत्सहे अर्धस्यापि तत् घटकाः काश्चन परिभाषाः अपि पठ्यन्ते तर्हि तस्यापि किमुत समग्रस्य ग्रन्थस्य विज्ञानेन परिस्कारांशः प्रक्रियांशः भाष्यस्य गूढतमाः सिद्धान्ताः तत्र निक्षिप्ताः सन्ति। तदीयेन विज्ञानेनैव छात्राणां सर्वेषां सर्वविधं कल्याणं भवति इत्यहं मन्ये। तत्र अहम् एकां परिभाषाम् अङ्गीकृत्य वदामि। सा च परिभाषा भवति कार्यम् अनुभवन् हि कारी निमित्ततया नाश्रियते। यतः सर्वैः आदितः एव उपक्रमः प्रकृप्तः ततः तन्मध्ये एव अहं पाण्डेयवर्यान् एवं प्रार्थये यद् मन्येऽहम् एषः कार्यक्रमः यावान् कालः यावति काले वा निर्धारितः भवतु अग्रेपि कदाचित् समयः स्यात् एवं समग्रस्यापि प्रभासेन्दुशेखरस्य यथा क्रममध्ययनं स्यात् बहु कल्याणाय भविष्यति। ते अवश्यमेव करिष्यन्ति इति निवेदये। अतः एव क्रमशः एव परिभाषाणाम् अध्ययनं स्यात्। तदर्थं कार्यम् अनुभवन् हि कारी निमित्ततया नाश्रियते इत्येषा परिभाषा अस्माभिः या मया वा विवेचनीया भवति। तत्र श्रीमता नागेशेन अस्याः परिभाषायाः सर्वान्ते लोकन्यायसिद्धा एषा परिभाषा इति सिद्धान्तः स्थापितः। प्राचाम् अनुरोधेन अस्याः परिभाषायाः प्रमाणत्वे कानिचन ज्ञापकस्थलानि अपि निर्धारितानि।
अतः परिभाषायाः अयं क्रमः पूर्वम् अवतरणं, पश्चात् परिभाषायाः स्वरूपं, ज्ञापकं, ज्ञापक के चर्चा, तदनु यदि विशिष्टांशाः प्रतिपाद्यन्ते अर्थः पश्चात् किं विशिष्टं वक्तव्यं भवति, ऐसा परिभाषा अनित्या नित्या संरक्षणीया न संरक्षणीया इत्यादि क्रमेण परिभाषाणां विवेचनं परिभाष्यनुशेखरे स्थापितम्। अतः तात्रादौ अवतरणे वयं चर्चां कुर्मः। अत्र अध्येता संहिता इत्यादि प्रयोगद्वयम् आश्रित्य अस्मिन् ग्रन्थे मूले परममूले परिभाषायाः अवतरणम् उपात्तम्। प्रत्येकस्मिन् अवतरणे तत् तावत् अयं ग्रन्थः प्रक्रियाप्रधानः। अतः यद्यपि सर्वे छात्राः विद्वांसः तथापि सौविध्याये अत्र कस्याचित् प्रक्रियायाः विवेचनं क्रियते। संहिता सीङ् धातुः अदादिगणे पठितः, अनन्तरं तिच् प्रत्ययः लोट् लकारो वा इडागमे गुणे अयादेशे पुनश्च सुप् निमित्तक कार्यादीनां कार्यादिकृते अनङ्गादिकृते संहिता इत्यादि प्रयोगः सिद्ध्यति। लोट् लकारे तासादीनां विधानेन सप्रयोगः सिद्ध्यति। भवन्तः जानन्ति तद्विषये मया किमपि विशिष्टं न चर्च्यते। लोट् लकारः तासागमः टित् लोपः यत्तुसामर्थ्यात् अवस्यापि टिल् लोपः इत्यादि कृत्वा गुणः अयादेशः संहिता इत्यादि रूपं जायते। अत्र एवमेव इङ् धातुः इङ् अध्ययने नियमेन अधिपूर्वको यो भवति। निपातानाम् अर्थस्य द्योतकत्वेपि तत्साहचर्येणैव तत्प्रयोगस्य विधानात्, अतः केवलस्य इङ् धातोः प्रयोगः क्वापि नोपलभ्यते अनुशासनात्। एवमेव तत्रापि त्रिच् कृते साक्षात् अत्र अनिट् धातुः गुणेयो भवति। अधि एता यणि कृते अध्येता इत्यादि इति रूपं भवति। अत्र किञ्चित् सूत्रं प्रवर्तते न वा प्रवर्तते इत्यस्मिन् विषये विचारः प्रवृत्तो भवति। तत्र निमित्त सप्तमी किञ्चित् सूत्रस्य क्वार्थः भवतु, केन प्रकारेण शाब्दबोधः स्यात्, अयं पक्षः विचारणीयो भवति। कस्य गस्य घस्य इति त्रयाणां समाहारः, तदनन्तरम् एते इतः किङितः सप्तम्यन्तं रूपं किङिति, काइति किति, गाइति गिति, गाइति गिति, एतन्निमित्तकः इगलक्षणः एतन्निमित्तके इगलक्षणे गुणवृद्धिः नास्तः। अतः अत्र इगलक्षणगुणवृद्धि महान् विचारः कृतः। तत्र इगलक्षणगुणवृद्धेः निषेधः अत्र वर्तते। पुनश्च अत्र सप्तमी भवति, तस्याः सप्तम्याः कोऽर्थः। यद्यपि कीदृशी इयं सप्तमी, उपपत् सप्तमी वा कारक सप्तमी वा, कारक
सप्तम्याः आधारोऽधिकरणम् अन्यत्र च विषयत्रयस्य प्रतिपादनं कृते वैषयिकी सप्तमी, औपश्लेषिकी सप्तमी, अभिव्यापकी सप्तमी, इयं निमित्त सप्तमी कुतः अन्वारब्धा? अतः अस्याः सप्तम्याः यस्य भावेन भावलक्षणम् इत्यादिना लाभं विधाय उपपद सप्तमीत्वम् अस्याः उपपाद्यते। यद्यपि कारकम् आश्रित्य जायमाना विभक्ति कारक विभक्ति ही, पदम् आश्रित्य जायमाना विभक्ति उपपद विभक्ति इत्यादिकं सामान्यं लक्षणं वयं पठामः, परन्तु सिद्धान्ततः एवं नास्ति। कारक व्यतिरिक्ता या सप्तमी अस्ति तस्याः अपि उपपदत्वेन समाचारः ख्यात एव। अतएव इष्टभावेन भावलक्षणम् इत्यस्याः सप्तम्याः उपपदविभक्तित्वम् अङ्गीकृतम् इति सर्वेषां सिद्धान्तः स्पष्टेव। अतः तदाधारेणैव अत्र निमित्तसप्तमित्वम् अत्र परिकल्पनीयम्। यद्यपि अस्मिन् विषये भूतिकारः बहुविशिष्टं लिखति, मतान्तरम् उल्लिखति, पर अहं सत्यं वदामि, एते पक्षाः भूतिकृता उपजीविताः उपजीव्याः इति न सन्ति। महाभाष्येऽपि पक्षद्वयस्यापि महता समारम्भेन उपस्थापनं तदेव आधृत्य भूतिकृतापि अन्ये टीकाकाराः अपि अत्र लिखितवन्तः। अत्र अयं विचारः, यदि सिद्धान्ततः अत्र निमित्तसप्तमी वर्तते, भास्कतापि निमित्तसप्तम्याः एव प्रतिपादनं कृतम्। एवमर्थः भवति कित् गीत गीत निमित्तके इगलक्षणे गुणवृद्धि न भवतः। एवं प्रकारेण अत्र निमित्तशब्दः लूता तन्तुदृष्टान्तेन कारणसामान्यपरः। अतः उपादानकारणस्यापि यद्यपि प्रस्थानान्तरे तत्र महती भिन्नता वर्तते, तथापि यत्र कारणसामान्यमाश्रित्य अयं प्रश्नः लूतातन्तुदृष्टान्तेन समुद्भूतः। एवं प्रकारेण अत्र यः इकारः स गित् वर्तते, तत्र गित् गकारणबन्धः इङ् सीङ् इत्यत्रापि गकारणबन्धः, इङ् इत्यत्रापि गकारणबन्धः। तस्य यस्मिन् स्थाने यस्य इकारस्य स्थाने गितः इकारस्य स्थाने एकारः उद्भाव्यः, तस्य उपादानस्य उपादानभूतनिमित्तस्य गित्वात् गुणः कथं स्यात्? गितनिमित्तकस्य गुणस्य निषेधात् तथा च अनुशासनं पाणिनीयमनुशासनं किङ् इति सूत्रम्। अत्रैव भूतिकारः विचारम् उपस्थापयति कि तावत् अत्र परसप्तमी कथं न स्यात्। परसप्तमी यदि स्वीकृता स्यात् तत्र के दोषाः सम्भवन्ति। अतः भूतिकन्मतसापेक्षं यदि व्याख्यानं कुर्मः तदा तस्य यत् प्रातिभं ज्ञानम् एतेन किं भवति? यत् छात्राः पठन्ति तेषां छात्राणां कृते अत्यन्तं प्रतिभा उदेति। अतः प्रतिभायाः संवर्धनाय भूतितिलकस्य केचन अंशाः अस्माभिः यथाशक्ति यथा भानम् उपस्थाप्यन्ते। तत्र निमित्त
कारणपरं निमित्तशब्दः सामान्यकारणपरः। अत्र यदि परसप्तमी अङ्गीक्रियते तदा औपश्लेषिकसप्तम्याः अङ्गीकारात् निर्दिष्टपरिभाषायाः उपस्थानात् सप्तमपदघटते शास्त्रे निर्दिष्टांशः पूर्वांशः षष्ठ्यंशः इति अंशस्य उपस्थानात् किंचित् अव्यवहितपूर्वत्वविशिष्टस्य इगन्ताङ्गस्य गुणः स्यात्, गुणो न स्यात्, वृद्धि न स्यात्, अयमर्थः उपस्थापनीयः। तदा अत्र यह गुण यम निमित्तम यदा यत् निमित्तम आदित्य सार्वधातुकारधातुकयोः परतः इगन्ताङ्गस्य गुणो भवति। एतदर्थकेन सूत्रेण सार्वधातुकपदेन धातुभिन्नस्य तिंसित् प्रत्ययस्य सार्वधातुकत्वम्, अतः तद्भिन्नस्य सार्वधातुकत्वं धातुभित्तस्य इत्यंशः अवश्यमेव तत्र अवधारणीयः, इत्यंशः अवश्यमेव अवधारणीयः। कृत्संज्ञायाः विधाने अयमाग्रहः न करणीयः। तद्धात्वाधिकारोक्ताः प्रत्ययाः कृत्संज्ञकाः भवन्ति, अधिकारमात्रं विधानम्, अतु धातोः विहितत्वविधानम् अपेक्षितमस्ति। अतः तिच् प्रत्ययपक्षे सार्वधातुकत्वं, तिङ् पक्षे सार्वधातुकत्वं, तत्परतः अव्यवहितपूर्वत्वविशिष्टस्य इगन्ताङ्गस्य गुणः स्यात्। एवं कृत्वा यदि गित् प्रत्ययाव्यवहितपूर्वत्वविशिष्टत्वेन इगन्ताङ्गस्य गुणः क्रियते तदा निषेधः स्यात्। अतः यदव्यवहितपूर्वत्वेन गुणस्य विधानं तस्य गित्वं नास्ति। एवं कृत्वा नास्ति कोपदेशः किमर्थं निमित्तसप्तम्याः समासरणं कर्तव्यम्। अत्र आचार्याः वदन्ति यदि अत्र परसप्तमी अङ्गीक्रियते तदा रोरवीति इत्यस्मिन् प्रयोगे महान् दोषः। रोरवीति भवता भाष्ये पठितं वसवो रोरवीति इत्यादि कृत्वा शब्दं करोति, पुनः पुनः शब्दं करोति इत्यादिना बहुभिः पठितम्। अस्य प्रयोगस्य सिद्धिः यतः प्रभासेन्दुशेखरस्य अयं प्रक्रियाग्रन्थः यदि प्रक्रिया सम्यक् उपस्थिता नास्ति तदा पठन पाठने क्लेशो भवति इति अहम् अनुभवामि। एवं प्रकारेण तत्र रुधातुः शब्दार्थकः, शब्दार्थे रौति शब्दं करोति, भाष्यकर्ता स्वयमेव व्याख्यातं शब्दार्थकः अयं। तदा यङ् प्रत्ययः पुनश्च यङ् इत्यस्य अनिमित्तकत्वात् यङ्गोचि च अतिपरतः चकारात् तं विनापि अनमित्तकत्वात् आदौ तस्य लोपः लोक इति कृत्वा पुनश्च यगन्तत्वेन अव्यवहितपूर्वांशे नलुन्ताङ्गस्य प्रवृत्तिः तदन्तत्वेन तद्विशिष्टस्य कार्याभिधाने तदन्ताङ्गस्य प्रवृत्तिः नास्ति। अव्यवहितपूर्वत्वावच्छिन्ना यत् उद्देश्यता तत्कार्यम् आङ्गं स्यात् अनाङ्गं वा स्यात् तत्रैव नलुन्ताङ्गस्य निषेधः। अतः यगन्तत्वेन द्वित्वविधानस्य तत्रापि यथानियमम् एकाचोदे प्रथमस्य इत्यादि अजादे द्वितीयस्य एतेषां सूत्राणामपि एकवाक्यतया यगन्तस्य धातोः प्रथमस्य एकाचः द्वित्वम् अजादिश्चेत् द्वितीयस्य एकाचः द्वित्वम् इत्यादिना रु इति जातं। गुणो यङ् लुकोः यङ् यङ् लुक् च अत्र विशिष्टं कश्चित् विलक्षणः एकदेशः। यङ् लुकोः
समग्रान् पूर्वी सापेक्षिता नास्ति यदि यंच इति यङौ तयोः लुक् तर्हि अर्थान्तरमेव शिष्यति। अतः यङ् लुक् इत्यादिना एक शेषः कृतः। अयमपि सिद्धान्तः कदाचित् भवद्भिः विचारणीयः। एवं प्रकारेण यङ् लुक् च अभ्यासस्य गुणो भवति। तथा रो रु इत्यादि प्रयोगः लट् लकारः तिप् प्रत्ययः तिबादेशः तस्य ईडागमे गुणे अवादेशे रोरवीत् इति प्रयोगः सिद्ध्यति। अत्र भवता अनुशासितं कित् गित् गित् अव्यवहित पूर्वत्व विशिष्टस्य गन्ताङ्गस्य गुणे कर्तव्ये निषेधः प्रवर्तताम्। एवं कृत्वा यो हि यङ् प्रत्ययः आसीत् तस्य लुङ् विधानं कृतं। तत्परतः किं निमित्तं किमुपजीव्य गुणो भवति इति नाग्रहः। तत्परतः परसप्तम्याश्रयणे तत्परतः गुणो न भवति, तस्य परत्वम् अव्याहतमेव। अतः तदाधारेण एव रोरवीत् इत्यस्यापि गुणनिषेधो भविष्यति। परन्तु अत्र अस्य दोषस्य निराकरणम् एवम् आचार्यः करोति। बहिरङ्गगुणस्य सिद्धत्वेन तत् पश्यन्तु। बहिरङ्गगुणस्य सिद्धत्वेन गुणः किम् उपजीव्य आत्मानम् अवस्थापयति। तिपिति यो हि प्रत्ययः तदाधारेण गुणः प्रवर्तते। निषेधस्तु यङाधारेण। अतः स्वप्रवृत्तौ निमित्तत्वेन आसीमानो यावान् समुदायः तद्विशिष्टं स्वापेक्षया अंतरंगम। अर्थात बहिरंगत्वेन चिकीर्षितं यत् शास्त्रमत्र गुणविधायकं शास्त्रं तस्य प्रवृत्तौ निमित्तत्वेन आसीमानो यावान् समुदायः तिप् इगन्तङ्ग तद् घटक निमित्तत्वेन घटकेतरा निमित्तकत्वेन संबन्धत्वेन निमित्तत्वेन यद् विशिष्टमस्ति निषेधशास्त्रं तत् स्वापेक्षया बहिरङ्गशास्त्रापेक्षया अन्तरङ्गशास्त्रम् अस्ति। अन्तरङ्गशब्दः बहिरङ्गशब्दः सापेक्षशब्दः वर्तते। सर्वथा कोऽपि अन्तरङ्गो न भवति, सर्वथा को बहिरङ्गो न भवति। किमपेक्षया अस्य अन्तरङ्गत्वं किमपेक्षया अस्य बहिरङ्गत्वं सापेक्षशब्दः। अतः एतत् शास्त्रं किमस्ति अभ्यनुज्ञां प्रसूते। यावत् निषेधशास्त्रस्य या निषेधशास्त्रं निषेध्यशास्त्रं वा परस्परम् अनुज्ञां न लभेते तावत् तस्य दृष्टिरेव न भवति। अतः निषेधांशे को गतिः। एवं कृत्वा अन्तरङ्गं गुणशास्त्रं तं दृष्ट्वा यदि अभ्यनुज्ञां न ददाति तदीयाम् अनुज्ञां यदि न लभते तदा तस्य निषेधप्रवृत्तिः न भवति। अतएव प्रयब्धा इत्यादौ पदद्वय वर्णद्वय सापेक्ष बहिरङ्गस्य सिद्धत्वात् तत् कश्चित् समाधिः युक्तः। एवं प्रकारेण अत्रापि अन्तरङ्गशास्त्रस्य गुणनिषेधस्य बहिरङ्गशास्त्रस्य गुणस्य तद्दृष्ट्या तद् असिद्धत्वात् समक्षे अनवस्थानात् अभ्यनुज्ञाम् अलभमानेन तेन तदीयम् अनुशासनं कथं स्वीकुर्यात् अतः तदपेक्षया तस्य सिद्धत्वं परिकल्पनं तस्य निषेधः परिकल्पयितुं न शक्यते। एवमेव उक्तं
अंतरंग प्रतिषेध दृष्ट्या बहिरंग गुणस्य सिद्धत्वेन बाधा योगात् तस्मात् यत् अपूर्वं फलं यदाधारेण निमित्त सप्तम्याः अवलम्बः कृतः तत्त्वस्माभिः अंतरंग बहिरंगतया बाधितः अतः तद्विषये यत् फल विषयणी चिंता फल प्रकारिका इच्छा फल विषयणी चिंता फल विषयणी इच्छा बहुविध स्थापिता आसीत् सा तस्माभिः प्रत्याख्याता बाधिता अतः तदर्थं रोरवित् इत्यादौ गुणः स्यात् इति बुद्ध्या निमित्त सप्तम्याः शरणं न कर्तव्यम् एवमेव कवयति सर्वेभ्यः प्रातिपदिकेभ्यः किब्बा वक्तव्यः नाम धातु प्रकरणे कि विशिष्टं वार्तिकमस्ति कविरी वाचरति कवयति कवयामि वयामि यामि च प्रसिद्धः श्लोकः तत्र कवित्यस्मात् प्रातिपदिकात् क्युप् प्रत्ययः तस्य सर्वापहार्य लोपः धातुत्वे लटि तस्य स्थाने तेपि अन्यच्च कार्ये कृते यदि गुणः प्राप्यते तेन किं भवति भवता परसप्तमी आश्रिता क्युप् प्रत्ययः तदव्यवहित पूर्वत्वेन इगन्ताङ्गस्य सत्वात् गुण निषेधः प्राप्नोति एवं प्रकारेण यथा रोरवित् इत्यत्र अस्माभिः दोषः अंतरंग बहिरंग माध्यमेन बाधितः तथैव अस्यापि दोषस्य वारणं कर्तुं शक्यते अतः एवं प्रकारेण अध्येता सहिता इत्यत्र दोषदाने मूलं कारणं निमित्त सप्तम्याः आश्रयणमेव आसीत् इदानीं निमित्त सप्तम्याश्रयणे च रोरवीत कवेत इत्यादि फलान्यासन तेषां सर्वेषां उपादानम् उपपादनं च अस्माभिः प्रकारान्तरेण कृतम् अतः तदर्थ संरक्षणपरा प्रयोगद्वयादि संरक्षण तत्परा निमित्त सप्तमी नाश्रयितव्या परसप्तम्याः एव आश्रयणं कर्तव्यम् यदि परसप्तमी आश्रयिते अध्येता सहिता इत्यादौ दोष एव नास्ति एवं प्रकारेण कश्चित् पक्षः उपस्थापितः श्रीमता भूतिकृता अग्रे विचारयामः यदि एवमर्थः अवधार्यते कित् गित् गित् अव्यवहित पूर्वत्व विशिष्ट सिगन्तङ्गस्य गुणवृद्धि नास्तः तदा अन्योपि कश्चित् दोषः समापतति भिन्नमिति भिद्धातुः प्रत्ययः तदाभ्यां निष्ठातो इत्यादि सूत्रेण तस्य निष्ठा इत्यस्य कार्यकृते दत्कार्यकृते परसवर्णादि कार्यकृते भिन्नमित्यादि प्रयोगः सिद्ध्यति तत्र भेदता इति रूपं वर्तते तत्र इगन्त अंगस्य गुणः अंगावयवस्यैकः गुणः इत्येकार्थः किंवा यदि अंगावयवस्यैकः गुणः इत्थंभूतार्थः साध्यते यतः अयं सिद्धान्तः खण्डितः नादानन्तर्ये वैष्टव्यक्लिप्तिः इत्यस्याः विषयस्य सत्त्वात् मूले पश्यन्ति तत्रैव अस्य पक्षस्य एकदेशित्वं यथा उगन्तलघुपदश्च इत्यस्मिन् सूत्रे विचारः कृतः अस्य पक्षस्य एकदेशित्वं श्रीमता नागेशेनैव कृतम् अतः इगन्ताङ्गस्य यदि निषेधः क्रियते अव्यवहित पूर्वत्व विशिष्टस्य निषेधः क्रियते तदा भिन्नमित्यादौ निषेधः न प्राप्नोति परसप्तम्याश्रयणे पश्यन्तु उगन्तलघुपदस्य इत्यस्मिन् सूत्रस्य यावत् व्याख्यानद्वयं भवद्भिः अवश्यम् अवधारणीयं तत् एकमेव व्याख्यानं प्रमाणं यदि स्यौनः इत्यादि भाष्य प्रयोगेण नादानन्तर्ये बहिष्टव्यक्लिप्तिः इत्यादि
परिभाषायाः संरक्षणोपायेन तत्र अवश्यमेव परिवर्तितव्यं, तद्ध्यानम् अवश्यमेव दातव्यं भवद्भिः। अतः अव्यवहितपूर्वत्वस्य भावात् गुणनिषेधः तत्र न प्राप्नोति एवं धिया पुगन्तलघूपदश्चैतन्येन गुणः तत्र स्यादेव। तत्र किं वक्तव्यं? तत्र एवं प्रक्लिप्तं त्रसि ग्रधि ध्रसि क्षिपे कुनुः तृष्णुः गधनुः जिष्णुः क्षिप्नुः इत्यादयः प्रयोगाः तत्र सिद्ध्यन्ति। एवं प्रकारेण कित्वस्य तत्र किं फलम्? एकमेव फलं कित्वस्य यद् गुणनिषेधः प्रवर्तताम्। भवद्भिर्तु पदसप्तम्याः श्रेणे अव्यवहितपूर्वत्वेन विधानं कृतम्। अत्र सर्वत्रापि त्रस् इत्यत्र सकारस्य ग्रदि धकारस्य ध्रसि मूर्धन्यसकारस्य क्षिपे पकारस्य व्यवधानम् अस्ति। कोऽर्थहानेन कृतेन कित्वेन, अतः अत्र गुणनिषेधोऽपि न स्यात्, अन्यथा प्रयोगाः सिद्ध्येरन्। तस्मात् तद्बलेन किमपि ज्ञापनं कर्तव्यम्। अतः एव किनोः कित्वसामर्थ्यात् एकवर्णव्यवधाने गुणनिषेधः, एकवर्णव्यवधानेऽपि गुणनिषेधो भवति इत्येवं ज्ञापनं कृत्वा भिन्नम् इत्यत्र एकवर्णव्यवधाने गुणनिषेधः भविष्यति। परन्तु यदि एवं विचारः क्रियते तदा भवतः इत्यत्रापि गुणनिषेधः भवितुमर्हति। एकवर्णव्यवधाने यदि सत्यपि गुणनिषेधः भवति तदा भवतः इति प्रयोगो न भवति। भूधातुः तस् प्रत्ययः सप् पुनश्च गुणः अवादेशः। अत्र विचारः कृतम्। अत्र सार्धातुकं प्रत्ययद्वयम्, एकः तिप्रत्ययः अपरः सप् प्रत्ययः। एवं प्रकारेण सप् प्रत्ययमाश्रित्य गुणो भवतु, तिप् प्रत्ययमाश्रित्य गुणो भवतु, धातु भू इति। परन्तु तिप् प्रत्ययाधारेण गुणः भवितुं नार्हति। भूसुस्तिङ्, भूधातोः सुधातोः तिङ्निमित्तकः गुणो न भवति। अतः तत् तिङ्निमित्तकस्य गुणस्य अभूत् इतिवत् अप्राप्तिरेव। अतः सप्निमित्तकः गुणः ध्येयः। एवं प्रकारेण सप्निमित्तके गुणे प्राप्तेपि तत्र एकवर्णव्यवधाने गुणस्य निषेधः स्यात् भवतु। तस्य इत्यस्य सार्वधातुकत्वात् अपित् सार्वधातुकत्वात् सार्वधातुकम् अपित्य अधिदेशेन गित्वात् एकवर्णव्यवधानस्य सत्वात् तत्रापि गुणनिषेधः प्राप्नोति। अयमेव अर्थः कृतः गितवर्णस्य अव्यवहितपूर्वस्य इकः गुणो न भवति एकवर्णव्यवधानेऽपि। अतः भवतः इत्यत्र गुणः न स्यात्। अत्र कहा कि तदर्थं तो अस्माभिः समाधानं चित्तमेव अशुद्धं बहिरङ्गमन्तरङ्गे। तत्र इदं समाधानमत्र न चलिष्यति। कथमित्येत् निषेधांशस्य बलवत्वात्। अतः
निषेधाश्च बलीयांसा इति परिभाषा अस्ति। अनया परिभाषया तस्याः बाधात् पुनश्च व्यापक साजात्यात् यतः त्रस् घृधि घृस् इत्यादि सर्वत्र हलवर्णः अस्ति, अतः ज्ञापक साजात्यात् हलवर्णस्य व्यवधानं सोढुं शक्यते। यदि इत्थं वदामः तदा अक्षयिष्टामित्यादौ दोषः। अक्षयिष्टामित्यादौ दोषः कथं तामित्यस्य गित्वात् हलवर्णस्य सकारस्य व्यवधानस्य सत्वात् सिद्धिं भवन्तः साक्षात् पश्यन्तु। भूतिं पठन्ति सकारस्य सत्वात् तत्पूर्वस्मिन् इकारस्य सत्वात् अत्रापि हलवर्णस्य व्यवधानसत्त्वेन निषेधः प्राप्नोति। एवं कृते अक्षयिष्टामित्यत्र दोषः समापतति। अत्र पुनश्च किमपि विज्ञापनं दीयते। ज्ञापक साजात्यादेव त्रसि इत्यत्र धात्वयो हलवर्णः अस्ति, अतः धात्वयो हलवर्णस्य व्यवधानं सोढुं शक्यते। नान्यस्य कश्चित् वर्णस्य इतः सर्वं हलवर्णस्य धात्वयो वर्णस्य यद्यपि साक्षात् धात्वयो हलवर्णस्य वक्तुं शक्यते, परन्तु बोधनाय सक्षमा इयं पद्धतिः। अतः क्रमशः आचार्याणां छात्राणां बुद्धौ धारयितुम् अयमुपक्रमः प्रकल्पितः। ज्ञापक साजात्यादेव अत्र किं बीजमिति आचार्याः स्वबुद्ध्या एव अयं परिकल्पयते इति न चिन्तनीयं। सर्वमेतत् ज्ञापक साजात्यादेव प्रामाण्यमुपजीव्येव आचार्यः वदति। अतः भवद्भिरपि ज्ञापक साजात्यात् धात्वयो हलवर्ण से व्यवधाने गुणनिषेधो भवति इति विचिन्तनीयम्। भवतः इत्यादौ हलवर्ण एव नास्ति। एवं प्रकारेण अक्षयिष्टाम् इत्यादौ धात्वयो हलवर्णः नास्ति। सिच् चिलि चिलि सिच् तस्य सिच्चः तस्य उपस्थितिरस्ति। एवं प्रकारेण कुत्रापि दोषः नास्ति। किमर्थं परसप्तमी नाश्रयेते? तत्र आचार्येण उक्तं भूता इत्यादौ डानिमित्तक गुणनिषेधानापत्या धात्व इत्यादि संकोचा संभवेन भवतः इत्यादौ गुणनिषेधापत्तेः परसप्तमस्य आश्रयणस्य शक्यत्वात्। किं तात्पर्यमस्य? गुता अयं गु धातुः विलक्षणे अर्थे, विलक्षणः अर्थः गु पुरीषु सर्गे अद्भुतः अर्थः। तत्र कुटादिगणे अस्याः समावेशः। तर्हि गाङ्कुटादिभ्यो ऐनित् गित् गाङ् धातुः यत् गाङ्गादेशः इणित्यस्य कुटादयः धातवः तेभ्यः परः इति भिन्नः अणिति भिन्नः प्रत्ययः गित् भवति। अयमर्थः प्रकल्पितः। एवं प्रकारेण तत्र भूता इति प्रयोगो भवति। भू धातु लोट् लकारः, किञ्च तस्य अनुबन्धादिक लोपे तिप् प्रत्ययः, अथ च सार्वधातुके साधातु संज्ञायां सपि प्राप्ते तं प्रबाध्य तासि एवं च भूतास्ति तीत्यस्य डा डित्व सामर्थ्यातमस्याप्त लोपे गुता इति प्रयोगः सिद्ध्यति। अत्र गुणः प्राप्नोति तथा च गुण इत्यस्य निषेधार्थम् अत्र एतेभ्यः परे
अयणित इति भिन्नः णितिभिन्नः प्रत्ययाः गितः स्युः अद्धगीष्ट इत्यस्य उदाहरणं गुता इत्यस्य उदाहरणं तदा तस्य कित्वम् अनुशासितम्। अत्र भवता यद् विज्ञातं धात्वयो हलवर्ण व्यवधाने एव किङ्गिच्चा इत्यस्य प्रवृत्तिर्भवति। तकारः हलवर्णः धात्वयो हलवर्णः नास्ति, अतः तदीयेन व्यवधानेन गुणस्य गुणनिषेधस्य प्राप्ति न भविष्यति, तत्तु गुणापत्ति स्यात्। अतः एवं प्रकारेण धात्व ज्ञापक साजात्यात् धात्वयो हलवर्णस्य यो हि संकोचः विहितः भवता स न समीचीनः। अतः एकवर्णमात्रस्यैव गुता इत्यत्र निषेधार्थम् एकवर्णमात्रस्यैव व्यवधानं सोढुं शक्यते। यदि एकवर्णमात्रस्य व्यवधानं शक्यते तर्हि भवतः इत्यादौ दोषः समापतत्येव। तस्मात् एतादृशं प्रपञ्चं विहाय निमित्तसप्तम्याः एव आश्रयणं कर्तव्यं। तस्यां निमित्तसप्तम्याम् आसीमाणायां निमित्तशब्दस्य कारणसामान्यपदत्वात् लूतातन्दुदृष्टान्तेन तस्याः सप्तम्याः आधारेण तत्र गुणनिषेधः प्राप्नोत्येव। तदर्थम् एषा परिभाषा कार्यम् अनुभवन ही कार्ये निमित्तता नाश्रीयते। हि शब्दः लोकदृष्टान्तपरः। अतः एवं प्रकारेण तत् एकस्मिन् प्रघट्टे भूतिकृता महता समारम्भेण विचारः कृतः। अग्रे चलामः। भवतां कश्चित् कालस्य निर्धारणविशेषस्तु नास्ति। अहं भवतां नियमान् न जाने, तथापि 5-10 क्षणान् अधिकं वहामः। तत्र अन्ये आचार्याः वदन्ति अयमपि पक्षः भाष्ये आरूढः एतन्न विज्ञेयं भूतिकृतैः उपज्ञातम्। अयमपि पक्षः भाष्ये समारूढः। भाष्यकारस्तु भगवान् एव। अतः किङ्गिच्चा इति परसप्तमी एव। अवधारयन्तु। परसप्तम्याश्रयणे पूर्वं रोरवित् इत्यदोषो दत्तः। तस्य वारणाय अन्तरङ्गपरिभाषायाः समाश्रयणं कृतं। पुनश्च भवतः इत्यत्र दोषः समापतितः। तद्वारणाय धात्वयो हलवर्णव्यवधाने एव ज्ञापक साजात्यात् एष नियमः स्वीकृतः। एतत् सर्वम् अङ्गीकृतं, तथापि गुता इत्यत्र दोषः कण्ठे पतितः। तद्बलेन तद्भयेन वा सर्वं ज्ञापक सापेक्षं ज्ञापक साजात्यम् अनपेक्ष एकवर्णस्यैव व्यवधानेन एक गुणनिषेधस्य अंगीकारः कृतः। अतः सर्वत्र व्याधिः तिष्ठति गुता इत्यस्मिन् प्रयोगे। तस्मात् गुता इत्यत्र कश्चित् वारणोपायः चिन्तनीयः। सर्वदति कुनोः कित्वसामर्थ्येन गुणविद्धि-निमित्त-प्रत्यय भिन्न हलव्यवधानं गृह्यते। अवलोकताम्। गुणवृद्धि-निमित्त-प्रत्यय भिन्न हलव्यवधानं गृह्यते। कुनोः
क्नित्व सामर्थ्येन, अर्थात क्नु प्रत्ययः तत्र यत् कित्वं पूर्वस्मिन् व्याख्याने सर्वत्रापि प्रकृतिसापेक्षं साजात्यं गृहीतं धातव हल इत्यादिना, लेकिन अस्मिन् पक्षे प्रकृतिसापेक्षं साजात्यम् अगृहीत्वा प्रत्ययसापेक्षं साजात्यं गृहीते। कथं तत् साजात्यं गृहीतव्यम्? कुनु इत्यति इत्यत्र परसप्तम्याश्रयणे एकत्र कुनु प्रत्ययः, तत्परस्मिन् गुणनिषेधः, मध्ये यदि अन्यः प्रत्ययः तदा तदीयेन व्यवधानेन तन्निषेधस्य किञ्चित् करत्वात् मध्यवर्तिनः प्रत्ययः निमित्तत्वमुपजीव्य तदाश्रयणे गुणविधानं स्यात्। अतः उक्तवान् सर्वत्रापि यत् कुनु प्रत्ययस्य विधानं तद् मध्ये हलवर्णस्य व्यवधानम् अस्ति, धातव हलवर्णस्य व्यवधानम् अस्ति, परन्तु गुणनिमित्तक प्रत्ययवर्णस्य व्यवधानं नास्ति सर्वत्रापि। अतः प्रकृतिप्रत्यय उभयोः या स्थितिः तदीयं साक्ष्यं तदीयं सामान्यं धर्ममाश्रित्य एवं विज्ञापयामः यत् व्यवधानं सोढुं शक्यते, परन्तु गुणविद्धि-निमित्तक प्रत्यय भिन्न हलव्यवधानमेव गृह्यते। गुत्ता इत्ययः तकार प्रत्ययः स गुणनिमित्तक प्रत्ययः, अतः तदीयव्यवधानेन निषेधस्य तस्य व्यवधानस्य सौलभ्यता नास्ति। अतः पुनश्च गुणविद्धि प्रत्यय निमित्ते भिन्न हलव्यवधानं सह्यते। गुता इत्यत्तु गुणनिमित्तक प्रत्ययस्य व्यवधानं तद्भिन्न प्रत्ययस्य व्यवधानं नास्ति। अक्षैष्टामित्यत्र विद्धिनिमित्तक हलव्यवधानान् न विद्धिनिषेधः। तत्र पूर्वस्मिन् वाक्ये लिखितमस्ति गुणविद्धि-निमित्त प्रत्यय भिन्न हलव्यवधानं सह्यते। गुणे यस्य निमित्तता विद्धौ यस्य निमित्तता तद्भिन्न यत् हलवर्णः तद्व्यवधानं सह्यते। अत्र अक्षैष्टामित्यत्र सर्वत्रापि सिच प्रत्ययस्य व्यवधानम्, अतः गुणविद्धि-निमित्त प्रत्यय भिन्न वर्णस्य व्यवधानं नास्ति, तदी व्यवधानमेव अस्ति। अतः निषेधो न भविष्यति, विद्धे निषेधो न भविष्यति। एवं प्रकारेण सवदति निमित्त सप्तमीवादिनां मतेपि अयं पक्षः अवश्यमेव स्वीकरणीयः। मध्यस्थिति तो काचित् अन्या अस्तु भवतु नाम, अन्यथा तां रूप गिन् निमित्तकत्वेन विद्धे निषेधः दुर्वारः एव स्यात्। अतः एतत् सर्वं विमिश्य पुनश्च गुता इत्यादिकं व्याख्यानं कृतम्। अन्ते अस्याः सर्वं विमिश्य रौरवीत इत्यत्र अवतरणस्य औचित्यम् उपपादितवान्। अयं प्रयोगः सर्वेषाम् उपज्ञातेव। कार्यमनुभवन् कार्यनिमित्तया नासीते तस्य अयं प्रसिद्धः प्रयोगः। किमर्थं तत्र चोदक्षेमः करणीयः। अतः सर्वत्रापि अचिकिं जे गृहीते देधमीते इत्यादि नाम तत्र संग्रहः कृतः। दुर्वचने इत्यस्य अर्थस्य काचित् दुत्तनिमित्ते घटकेचि प्रत्यय इत्यादि अर्थः कृतः।
एकस्मिन् समग्रे दिने समग्रस्य परिभाषा जातस्य व्याख्यानं कर्तुम् अशक्यम्। अतः कदाचित् पुनः अवसरः स्यात् अग्रिमे व्याख्यानं करिष्यामः। एवं प्रकारेण अहमेवं विनिवेदयामि यत् स्थनिलाक्षैतरी इत्यादि रूपं यद् ज्ञापकम् उपन्नस्तं तन्नागेश मते व्यवहारत्वेन परिकल्पनीयं भवति। तत् यथा अत्र व्यवहारः, यथा हि लोकव्यवहारः आसीतः, अयं लोकव्यवहारः अस्ति, स एव लोकव्यवहारः आचार्येण पाणिनापि अङ्गीकृतः इत्यादि रूपेण ज्ञापक शब्दम् अनुपन्नस्य इत्यादि रूपेण अयमपि आदृतः इत्यादि रूपेण व्याख्यानं कर्तव्यम्। यद्यपि अत्र बहु वक्तव्यं तथापि समयः जातः। अहं मन्येऽहं भवतां कः क्रमः इति मया सम्यक् न ज्ञायते। इत्युक्त्वा कदाचित् अग्रिमः यदि यस्य व्याख्यानस्य संवर्धनं भवेत्, अग्रिमांशः कदाचित् पुनः विचारणीयः स्यात्। महान् विचारः। अहम् एवं प्रार्थये सर्वानपि भवतः यत् अनेन विचारेण सिद्धान्तकौमुद्याः समग्रमाकलनं, सूत्रार्थाश्च कथं करणीयाः, परिष्काराश्च कथमनुसन्धेयाः, रूपाणि विशिष्टानि रूपाणि किञ्चाकृतप्रक्रियायाः नामधातुप्रक्रियायाः अन्यच्च सुबुद्ध्या उपज्ञातप्रक्रियायाः यथा विज्ञानं भूततिलकस्य पठनपाठने भवति, अन्यथा तत् कर्तुं न शक्यते। ऐसा प्रक्रिया अभ्यासप्रक्रिया वर्तते। अतः भवन्तः भाग्यशालिनः। रमाकान्तपाण्डे सदस्याः अत्यन्तं विद्या मतल्लजाः आचार्याः वर्तन्ते। तेषां सन्निधौ भवतां पठनं भवति। अयमुपक्रमः येषां पुण्यचरितानाम् अवदाचरितानां पावनस्मृतौ समारब्धः, तत्तु अत्यन्तं महते पुण्याय अत्यन्तं अभ्युदयाय वर्तते एव। अतः तत् समवेतान् सर्वानपि अहं यथा यथं अभिवाद्य, विशेषतः पाण्डेवर्यान्, राजकुमारमिश्र महाभागान्, यावन्तः अपि विद्वांसः वर्तन्ते तेषां कृते आत्मनः अभिवन्दनं विनिवेद्य अहम् अत्र एतावति काले एव विरामं करोमि। तत्र भवन्तः धन्यवादाः। अहं यद्यपि मया किमपि न विशिष्टम् आकृतं, विशिष्टं ज्ञानमपि नास्ति, इदानीं कदा कदा पठितम्, इदानीं तु किं लघुकौमुदी यदि केचन पठन्ति तदेव वयं धन्याः भवामः। तथापि ईदृशानां पूज्यपादानां गुरुवर्याणां मुखात् श्रवणं किञ्चित् अभ्यासः, तत्र कश्चित् अभ्यासोऽपि कृतः, तथापि किञ्चित् स्मर्यते। तेषां पाठनम् अद्भुतमेव आसीत्। तान् प्रणम्य तेषामेव चरणौ इमां वाणीम् अवसायामि। सर्वेभ्यो नमो नमः, प्रणामः। प्रणामः। भवद्भिः